संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने अंतः बहिः इन दोनों अवयवों के बारे में जानकारी प्राप्त की है। अब हम उसका अभ्यास करेंगे। आगे 2-3 नूतन शब्दों का भी अभ्यास करेंगे। नमो नमः। सर्वेषां हार्दं स्वागतम्। संस्कृत संभाषणस्य अभ्यासं कुर्मः किम्? पूर्वतन पाठे अन्तः बहिः इत्यनयोः अभ्यासं कृतवन्तः। इदानीं तस्यैव पुनस्मारणं कुर्मः। प्रकोष्ठः, प्रकोष्ठस्य अन्तः दीपः अस्ति। प्रकोष्ठात् बहिः पादरक्षा अस्ति। गृहस्य अन्तः प्रकोष्ठः अस्ति। गृहात् बहिः मार्गः अस्ति। वाक्यानि वदन्ति वा? एकं मन्दिरम् अस्ति। चिन्तयतु, एकं मन्दिरम् अस्ति। मन्दिरस्य अन्तः किम् अस्ति? मन्दिरात् बहिः किम् अस्ति? भवान् वदतु। मन्दिरस्य अन्तः देवः अस्ति। उत्तमम्। मन्दिरात् बहिः किम् अस्ति? भवती वदतु। मन्दिरात् बहिः पादरक्षा अस्ति। उत्तमम्। इदानीं वाक्यानि वदन्ति वा? भवती वदतु। मन्दिरात् बहिः मार्गः अस्ति। उत्तमम्। मन्दिरस्य अन्तः भक्ताः सन्ति। उत्तमवाक्यम्। मन्दिरस्य अन्तः घण्टानादः भवति। भवती वदतु। मन्दिरस्य अन्तः अर्चकः अस्ति। मन्दिरात् बहिः भिक्षुकः अस्ति। उत्तमम्। मन्दिरात् बहिः भक्ताः प्रदक्षिणं कुर्वन्ति। भवान् वदतु। मन्दिरात् बहिः वानराः सन्ति। मन्दिरात् बहिः पर्वतः अस्ति। मन्दिरात् बहिः सरोवरम् अस्ति। उत्तमम्। मन्दिरस्य अन्ते मम मित्रम् अस्ति। मन्दिरस्य अन्तः मम मित्रम् अस्ति। वदतु। मन्दिरस्य अन्तः मम मित्रम् अस्ति। अहम् इदानीं किञ्चित् चित्रं लिखामि। भवान् आगच्छतु। भवान् इतोपि एकां रेखां लिखतु। उत्तमम्। भवान् आगच्छतु। इतोपि एकां रेखां लिखतु। उत्तमम्। भवान् आगच्छतु। इतोपि दीर्घां रेखां लिखतु। उत्तमम्। सः इतोपि दीर्घां रेखां लिखितवान्। भवत्याः नाम किम्? मम नाम गौरी। इतोपि उच्चैः वदतु। मम नाम गौरी। इतोपि उच्चैः का वदति? अक्षता वदतु। मम नाम अक्षता। उत्तमम्। इतोपि उच्चैः का वदति? मम नाम दीप्ति। उत्तमम्। भवान् आगच्छतु। भवान् अ लिखतु। इतोपि बृहत् लिखतु। इतोपि बृहत् लिखतु। इतोपि बृहत् कः लिखति? उत्तम। इतोपि, इतः अपि, इतोपि, इतोपि,
इतोपि अहं किञ्चित् संगीतं जानामि अहम् इतोपि संगीतं ज्ञातुम् इच्छामि अहं किञ्चित् संस्कृतम् अधीतवान् अहम् इतोपि संस्कृतम् अध्येतुम् इच्छामि किञ्चित् अभ्यासं कुर्मः वा अहं बाबुलालः किञ्चित् खादति इति वदामि भवन्तः बाबुलालः इतोपि खादितुम् इच्छति इति वदन्तु बाबुलालः किञ्चित् खादति अनिता विलम्बेन निद्रां कृतवती राकेशः किञ्चित् श्रुतवान् मोहनः स्वल्पं वदति इतोपि वक्तुम् इच्छति युवराजः किञ्चित् क्रीडितवान् सीता संगीतं गीतवती इदानीं वदन्तु भवन्तः पठन्ति लिखन्ति भाषणं कुर्वन्ति इतोपि किं किं कर्तुम् इच्छन्ति अहम् इतोपि अभिनयं कर्तुम् इच्छामि अहं किञ्चित् आङ्ग्लभाषां जानामि इतोपि ज्ञातुम् इच्छामि अहम् इतोपि दानं कर्तुम् इच्छामि उत्तमम् अहं किञ्चित् सङ्गीतं जानामि अहं किञ्चित् सङ्गीतं जानामि इतोपि ज्ञातुम् इच्छामि अहम् इतोपि चित्रलेखनम् इच्छामि अहं नृत्यं किञ्चित् जानामि इतोपि ज्ञातुम् इच्छामि अहम् इतोपि पठितुम् इच्छामि उत्तमम् अहं भरतनाट्यं किञ्चित् जानामि इतोपि ज्ञातुम् इच्छामि अहं इतोपि कवितां लेखितुम् इच्छामि अहम् इतोपि दूरदर्शनं द्रष्टुम् इच्छामि भवान् इतोपि किं कर्तुम् इच्छति मम किञ्चित् सामान्यज्ञानम् अस्ति अहम् इतोपि ज्ञातुम् इच्छामि अहम् इतोपि सङ्गीतं श्रोतुम् इच्छामि अहम् इतोपि क्रीडितुम् इच्छामि अहम् इतोपि नाटकं द्रष्टुम् इच्छामि अहम् इतोपि भगवद्गीतां ज्ञातुम् इच्छामि अहम् इतोपि संस्कृतं ज्ञातुम् इच्छामि उत्तमम् अहम् इतोपि वेदमन्त्रं पठितुम् इच्छामि अहम् इतोपि तबलावादनं कर्तुम् इच्छामि अहम् इतोपि पादकन्दुकं क्रीडितुम् इच्छामि उत्तमम् इतोपि अर्थम् अवगच्छति वा इतः अपि इन दोनों शब्दों के योग से बना है इतोपि शब्द जिसका अर्थ है और भी या थोड़ा और भी ज्यादा और भी कम इत्यादि अर्थ में इसका प्रयोग होता है अब आप एक दृश्य देखिए जिसमें इसका प्रयोग किया गया है वत्से इतोपि निद्रा नागता वा नेत्रनिमीलनं करोतु देवं स्मरतु तदा निद्रा आगच्छति किं भोः इतोपि निद्रा नागता वा इतोपि निद्रां न करोति चेत् ताडयामि अस्तु अहमेव शाययामि इतोपि निद्रा न आगता वा अष्टवादनम् अभवत् मञ्जुनाथः इतोपि न आगतवान्
भोः कस्य प्रतीक्षामस्ति? मञ्जुनाथस्य। सः इतोपि न आगतवान्। इतोपि नागतवान् वा? नहि। मञ्जुनाथः इतोपि न आगतवान्। मञ्जुनाथः इतोपि नागतवान्? अत्र कः गीतं सम्यक् गायति? भवान् गायति वा? अहं न गायामि। भवान् गायति वा? अहं न गायामि, श्रीपादः गायति। श्रीपादः गायति वा? एकं संस्कृतगीतं गायतु। वातापि गणपतिं भजेऽहं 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 सङ्गीतम् इत्युक्ते स्यम् अहं बहु इच्छामि। सङ्गीतम् इत्युक्ते मम बहु आनन्दः अस्ति। पायसम् इत्युक्ते अहं चषकद्वयमपि पिबामि। इत्युक्ते इत्युक्ते कविः इत्युक्ते कालिदासः रमणीयकाव्यं लिखितवान्। तबलावादकः इत्युक्ते जाकिर हुसैन। आदिकविः इत्युक्ते कः? उत्तमम्। आदिकाव्यम् इत्युक्ते किम्? नाटकम् इत्युक्ते अभिज्ञानशाकुन्तलम्। नाटकम् इत्युक्ते किम्? संस्कृतिः इत्युक्ते भारतीय संस्कृतिः। संस्कृतिः इत्युक्ते अहम् इदानीं शब्दद्वयं वदामि। इत्युक्ते योजयित्वा वाक्यं वदन्तु। लम्बोदरः गणेशः। दाशरथिः श्रीरामः। वैनतेयः गरुडः। सौमित्रिः लक्ष्मणः। गिरिजा पार्वती। पाकशासनः देवेन्द्रः। अच्युतः श्रीकृष्णः। गाङ्गेयः भीष्मः। कौन्तेयः अर्जुनः। वाग्देवी सरस्वती। नेताजी सुभाष चंद्र बोस। राजाजी राजगोपालाचार्यः। जेपी जयप्रकाश नारायणः। चेन्नई मद्रास। मुंबई बॉम्बे। इत्युक्ते इदानीं भवन्तः वाक्यानि वदन्ति वा? वृष्णिवंशप्रदीपः इत्युक्ते श्रीकृष्णः। उत्तमम्। अन्य कः वदति? छलवादी इत्युक्ते दुर्योधनः। भ्रातृवत्सलः इत्युक्ते लक्ष्मणः। भ्रातृवत्सलः इत्युक्ते लक्ष्मणः।
दशग्रीवः इत्युक्ते रावणः। उत्तमम्। धाता इत्युक्ते ब्रह्मा। षण्मुखः इत्युक्ते सुब्रह्मण्यः। उत्तमम्। विघ्नेश्वरः इत्युक्ते गणेशः। कृष्ण इत्युक्ते द्रौपदी। द्रौपदी। कृष्णा इत्युक्ते द्रौपदी। वदतु। कृष्ण इत्युक्ते द्रौपदी। उत्तमम्। दानशूरः इत्युक्ते कर्णः। उत्तमम्। अत्र पाञ्चाली इत्युक्ते द्रौपदी। बादरायणः इत्युक्ते व्यासः। धर्मराज इत्युक्ते युधिष्ठिरः। पुनः वदतु। धर्मराजः इत्युक्ते युधिष्ठिरः। पतिव्रता इत्युक्ते सीता। पार्थः इत्युक्ते अर्जुनः। मेघश्यामः इत्युक्ते कृष्णः। सत्यवादी इत्युक्ते हरिश्चन्द्रः। महादेवः इत्युक्ते शङ्करः। भगवद्गीता पुस्तकम्। भगवद्गीतायाः आरम्भे पार्थाय प्रतिबोधिताम् इति श्लोकः अस्ति। भगवद्गीतायाः आरम्भे पार्थाय प्रतिबोधिताम् इति श्लोकः अस्ति। भगवद्गीतायाः अन्ते यत्र योगेश्वरः कृष्णः इति श्लोकः अस्ति। आरम्भे अन्ते। कक्ष्यायाः आरम्भे शिक्षकः नमो नमः इति वदति। कक्ष्यायाः अन्ते धन्यवादः इति वदति। आरम्भे अन्ते। कार्यक्रमस्य आरम्भे दीपज्वालनं कुर्वन्ति। कार्यक्रमस्य अन्ते वन्दनार्पणं कुर्वन्ति। कक्ष्यायाः आरम्भे शिक्षकः वाक्यं वदति। कक्ष्यायाः अन्ते अभ्यासं कारयति। पूजायाः आरम्भे विनायकस्तोत्रं वदन्ति। पूजायाः अन्ते आञ्जनेयस्तोत्रं वदन्ति। कविः काव्यस्य आरम्भे मङ्गलाचरणं करोति। काव्यस्य अन्ते अपि मङ्गलाचरणं करोति। आरम्भे अन्ते। वदतु। आरम्भे अन्ते। इदानीं वाक्यं वदन्ति वा? आरम्भे अन्ते। कः वदति? अहं मङ्गलकार्यस्य आरम्भे गणेशं नमामि। उत्तमम्। कार्यस्य आरम्भे विनायकं स्मरामः। सम्यक्। अहं दिनस्य आरम्भे देवं नमामि। उत्तमम्। अहं भोजनस्य अन्ते फलं खादामि। उत्तमम्। अहं भोजनस्य आरम्भे अन्ते च हस्तप्रक्षालनं करोमि। सम्यक्। नाटकस्य आरम्भे नान्दीगीतं गायन्ति। उत्तमम्। अहं पठनस्य आरम्भे पूजां करोमि। उत्तमम्। अहं भोजनस्य आरम्भे श्लोकं वदामि। उत्तमम्। अहं निद्रायाः आरम्भे देवं नमामि। अहं भोजनस्य अन्ते तक्रं पिबामि। भवान् वदतु। अध्ययनस्य आरम्भे अहं देवं स्मरामि। दिनस्य आरम्भे अहं स्नानं करोमि। हरिकथामृतस्य आरम्भे मङ्गलश्लोकः अस्ति। कार्यक्रमस्य अन्ते वन्दे मातरं गायामः। सम्यक्। अहम् आरम्भे पद्यं पठामि, अन्ते कण्ठपाठं करोमि। सम्यक्। कक्ष्याः अन्ते घण्टानादः भवति। कक्ष्यायाः अन्ते। कक्ष्यायाः अन्ते घण्टानादः भवति। उत्तमम्। शालायाः आरम्भे सर्वे प्रार्थनां कुर्वन्ति। उत्तमम्। आरम्भे। वदतु। आरम्भे अन्ते। अन्ते। इदानीं वयम् एकं सुभाषितं शृणुमः। उपार्जितानां वित्तानां त्यागैव हि रक्षणम् तडागोदर संस्थानां परीवाह इवाम्भसाम् उपार्जितानां वित्तानां त्यागये
रक्षणं तडागोदर संस्थानां परिवाह इवाम्भसां परिवाह इवाम्भसां परिवाह इवाम्भसां। सुभाषितस्य अर्थः एवमस्ति। सम्पादितस्य धनस्य रक्षणं सत्पात्रे विनियोगेन एव भवति। स एव धनरक्षणस्य उत्तमः मार्गः। अत्र एकम् उदाहरणं यथा तडागे विद्यमानं जलम् अपेक्षायां सत्यां यदा बहिर्गच्छति तदा एव तत्रत्यं जलमपि शुद्धं भवति, तडागः अपि संरक्षितः भवति। अन्यथा तडागः भग्नः भवेत्। एवमेव सञ्चितस्य धनस्य अपि त्यागेन एव रक्षणं भवति इति सुभाषित तात्पर्यमस्ति। सुभाषित का अर्थ ये है, अपने द्वारा अर्जित किए धन को दूसरों की भलाई के लिए त्याग करने से ही धन का वास्तविक संरक्षण होता है। जैसे जब तालाब पानी से भर जाता है तब तालाब के बांध को थोड़ा सा काटकर तालाब के पानी को निकालकर ही तालाब सुरक्षित बन पाता है। उसी प्रकार धन के दान करने से ही धन की सुरक्षा होती है। वयम् इदानीम् एकं दृश्यं पश्यामः यत्र एतस्य उपयोगः भवति। भो, कृष्णमन्दिरं कुत्र अस्ति? अष्टममुख्यमार्गस्य आरम्भे एव अस्ति। पत्रालयः? स तु नवममुख्यमार्गस्य अन्ते अस्ति। धन्यवादः, स्वागतम्। अहम् इदानीम् एकां कथां वदामि, सावधानं शृण्वन्तु। पूर्वं भारते हर्षमहाराजस्य शासनम् आसीत्। तस्मिन् समये चीनदेशस्य पर्यटकः ह्युआन् स्वाङ्ग् महोदयः भारतम् आगतवान्। भारते सर्वत्र पर्यटनं कृतवान्, भारतीय संस्कृतिम् अधीतवान्, अत्रत्यानां जनानां विषये सम्यक् परिशीलनं कृतवान्, अत्र ग्रन्थानाम् अमूल्य वस्तूनां संग्रहणं कृतवान्। प्रस्थानसमये ह्युआन् स्वाङ्ग् महोदयः हर्षचक्रवर्तिनं दृष्टवान्, स्व अनुभवम् उक्तवान्, महाराजाय धन्यवादसमर्पणमपि कृतवान्। महाराजः अपि अतीव सन्तुष्टः। सः ह्युआन् स्वाङ्ग् महोदयाय राजश्री नामिकां नौकां दत्तवान्। 20 वीरान् अपि ह्युआन् स्वाङ्ग् महोदयेन सह प्रेषितवान्। प्रेषणसमये हर्षमहाराजः वीरान् उक्तवान्, भोः वीराः, अस्यां नौकायाम् अनेके धर्मग्रन्थाः, अनेकानि ऐतिहासिकवस्तूनि च सन्ति। एतानि च भारतीयसंस्कृतेः प्रतीकानि, अमूल्यानि च। अतः एतेषां रक्षणं भवताम् आद्यं कर्तव्यम् इत्युक्तवान् हर्षमहाराजः। समुद्रे यात्रा आरब्धा। अनेकदिनपर्यन्तं कोऽपि विघ्नः न सञ्जातः। एकस्मिन् दिने समुद्रे चण्डमारुतः आरब्धः। नौका दोलायमाना सञ्जाता। नौका भग्ना भवेद्वा इति संशयः उत्पन्नः। भीतः प्रधाननाविकः उक्तवान्, इदानीं नौका भग्ना भवेत्, प्राणान् रक्षन्तु, अत्र विद्यमानानि पुस्तकानि ऐतिहासिकवस्तूनि च समुद्रे क्षिपन्तु इत्युक्तवान्। तदा योधनायकः उक्तवान्, भोः वीराः, एतेषां धर्मग्रन्थानाम् अमूल्यवस्तूनां तद्वारा
भारतीय संस्कृतेः रक्षणम् अस्माकम् आद्यं कर्तव्यं। तदर्थं सर्वे सिद्धाः भवन्तु। प्राणादपि कर्तव्यं परिपालनीयम् इति। तदा वीराः सर्वे एकैकशः तृणमिव स्वशरीरं समुद्रे क्षिप्तवन्तः। संस्कृतिरक्षणार्थं स्वप्राणानपि समर्पितवन्तः। संस्कृतिरक्षणार्थं भारतीयानां कर्तव्यतत्परतां दृष्टवतः ह्युआन् स्वाङ्ग् महोदयस्य नेत्रतः अश्रुप्रवाहः सञ्जातः। सर्वे कथां ज्ञातवन्तः किल? धन्यवादः। नमो नमः। इसके साथ ही अब यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद। Thank you.